राम राम राम। गुरुरेव गतिर्गुरुमेव भजे। गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः। मतिरस्ति गुरौ मम पाहि गुरो। गुरुरेव गतिर्गुरुमेव भजे। गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः। मतिरस्ति गुरौ मम पाहि गुरो। गुरुरेव गतिर्गुरुमेव भजे। गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः। मतिरस्ति गुरौ मम पाहि गुरो। शारदा शारदां भोजवदना वदनाम्बुजे। सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत्। तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत्। असाध्य साधक स्वामिन् असाध्यं तव किं वद। रामदूत दया सिन्धो मत्कार्यं साधय प्रभो। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। व्यासं वसिष्ठनप्तारम् शक्तेः पौत्रमकल्मषम् पराशरात्मजौ वन्दे शुकतातं तपोनिधिम्। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विश्वस्मै नमः। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। राम राम राम. Welcome to all for today's session of Learn to Chant Shri Vishnu Sahasranama Stotram. Today's session will be a practice session. We will be practicing the shlokas from the Phalashruti. So first, let us all chant the Phalashruti once completely. Then participants who are willing to chant may raise their hands. I would unmute the participants and they can chant the shloka. Now we will completely revise the Phalashruti once and then we will start the practice. Bhishma uvacha इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण
प्रकीर्तितम् य इदं शृणुयान्नित्यम् यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम् भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमधीयानः श्रद्धा भक्ति समन्वितः युज्येतात्मसुखक्षान्ति श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौः चन्द्रार्कनक्षत्रा खन्दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं स यक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मः धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमञ्चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यं विद्याः शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः
त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतः विष्णोर्व्यासेन कीर्तितम् पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवमोन्नम इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्राता भव जनार्दन श्रीभगवानुवाच यो मान्नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय ओन्नम इति व्यास उवाच वासनाद्वासुदेवस्य वासितं भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तुत ओन्नम इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैर्नित्यम् श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम नाम वरानन ओन्नम इति ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे ओन्नम इति सञ्जय उवाच यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानां योगक्षेमौ वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे आर्ता विषण्णाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रम् विमुक्तदुःखाः सुखिनो भवन्ति कायेन वाचा मनसेन्द्रियैर्वा
बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि इति श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रम् सम्पूर्णम्। ॐ तत्सत्। The participants who would like to chant are requested to raise their hand. Sudha Bhagini. Bhishma Uvacha. भीष्म उवाच इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम्। धन्यवादः भगिनी। तुंगभद्रा भगिनी। राम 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 जी। राम राम। यैनं शृणुयान् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किंचित् सौमुत्रेह च मानवः। धन्यवादः भगिनी। थैंक यू। रीता भगिनी। राम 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 राम। वेदान्तगो ब्राह्मणस्यात् क्षत्रियो विजयी भवेत् वैश्यो समृद्ध्यात् शूद्रः सुखमवाप्नुयात्। धन्यवादः भगिनी। अपूर्वा भगिनी। धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम्। धन्यवादः भगिनी। धन्यवाद। अनीता भगिनी। राम राम भगिनी। राम राम राम। भक्तिमानस्य सथोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत्। धन्यवादः भगिनी। ज्योत्स्ना भगिनी। यस्य प्राप्नोति विपुलं जनति प्रदानमेव च अचलां श्रेयाप्नोति श्रेयः प्राप्नोति अनुत्तमम्। धन्यवादः भगिनी। दीपा भगिनी। राम राम राम। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः। धन्यवादः भगिनी। कमला भगिनी। राम राम भगिनी। राम राम। रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येदापन्न आपदः। धन्यवादः भगिनी। राम राम। राम राम राम। रामनाथन महोदय। राम राम। राम राम राम। दुर्गान्यतिरत्यासु पुरुष पुरुषोत्तमं सुवर्णाम सहस्रेण नित्यं भक्ति समन्वितः। धन्यवादः महोदय। ललिता भगिनी। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। भगिनी, one small observation. Brahma Sanatanam. Okay, thank you. Brahma Sanatanam. Yati Brahma Sanatanam. Okay, thank you. Dr. Sejal.
न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते। धन्यवादः भगिनी। नमो नमः। नमो नमः। श्रुतकीर्ति भगिनी। Are you able to hear me? यस भगिनी। Okay. इमं स्तवमधीयानः श्रद्धा भक्ति समन्वितः युज्येतात्मसुखक्षान्ति श्रीधृति स्मृति कीर्तिभिः। धन्यवादः भगिनी। बलवंत महोदय। न क्रोधो न च मात्सर्यं न लोभो न शुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। धन्यवादः महोदय। धन्यवाद। आनंदी भगिनी। राम राम भगिनी। राम द्यौ राम। चंद्र नक्षत्रां खं दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः। धन्यवादः भगिनी। राम राम भगिनी। राम राम। विनय महोदय। ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम्। धन्यवादः महोदय। वसंती भगिनी। राम राम बेणी। राम राम। इन्द्रियाणि मनो बुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च। धन्यवादः भगिनी। वासुदेवात्मकान्यो। गीता भगिनी। जय श्री कृष्ण। जय श्री कृष्ण। सर्वागमानामाचारः प्रथमं परिकल्पते आचार प्रभवो धर्मः धर्मस्य प्रभुरच्युतः। धन्यवादः भगिनी। धन्यवादः। श्रीकुमारी भगिनी। ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमं चेदं जगन्नारायणोद्भवम्। धन्यवादः भगिनी। जम्बुनाथन महोदय। नमस्कार भगिनी। नमस्कार महोदय। राम राम। योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानं एतत् सर्वं जनार्दनात्। धन्यवादः महोदय। धन्यवादः। राम राम। राम राम। रामस्वामी महोदय। येगो विष्णुर्महद्भूतम् पृथग्भूत अनेक च त्रीन् लोकान् व्याप्तभूतात्मा भुङ्क्ते विश्वभुगव्ययः। धन्यवादः महोदय। धन्यवाद। कृष्णन महोदय। राम राम। राम राम। राम। इमं स्तवं भगवतः विष्णुरेशेन कीर्तितं पठेते इच्छेत् पुरुषः श्रेय प्राप्नोति सुखानि च। धन्यवादः महोदय। धन्यवादः। Participants who would like to chant are requested to raise their hand. Participants who have not got a chance, please you can raise your hand. Ranganathan Mahodaya. Ranganathan Mahodaya. विश्वेश्वरमजं देवं
जगतः प्रभुमव्ययम् भजन्ति पुष्कराक्षं न ते यान्ति पराभवम्। धन्यवादः महोदय। जय श्री कृष्ण। अदिति भगिनी। Namaskaram. You able to hear me? Yes, yes भगिनी. Padmapatra Vishalaksha Padmanabhasurottama Bhaktanam Anuraktanam Trata Bhavajanardhana. धन्यवादः भगिनी. धन्यवादः. सेतु महोदय. राम राम राम. राम राम. श्री भगवानुवाच यो मां सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः ॐ नम इति. धन्यवादः महोदय. धन्यवादः. मेघा भगिनी. व्यास उवाच वासनाद्वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते. श्रीवासुदेव नमोऽस्तु त. ॐ नम इति. धन्यवादः भगिनी. धन्यवादः. युवराज महोदय. पार्वत उवाच केनोपयेन लघुना विष्णुर्नाम सहस्रकं पठेत् पंडितैर्नित्यं श्रोतुमिच्छामः प्रभु. महोदय, one small observation. पठ्यते पंडितैर्नित्यं. That place and पार्वत्युवाच. Okay. धन्यवादः महोदय. अनिल महोदय. ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने. श्रीराम नाम वरानन ओम नम इति. Mahodaya, one small request. Could you please chant the shloka 3 times? Okay. More times. ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने. श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने. श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने. श्रीराम नाम वरानन ओम नम इति. धन्यवादः महोदय. Thank you. Participants who would like to chant are requested to raise their hand. Anita Bhagini, I think the first time there was an internet issue. There was net issue, ma'am. Sorry. I'll chant now. Yes, ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः. सहस्रकोटियुगधारिणे ॐ नम इति. धन्यवादः भगिनी. Thank you. नंदिनी भगिनी. संजय उवाच यत्र योगेश्वर कृष्ण यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूति ध्रुवा नीतिर्मम मम ध्रुवा नीतिर्मतिर्मम. ध्रुवा नीतिर्मतिर्मम. धन्यवादः भगिनी.
Vijaya Sundaram. Ram. Ram Mahodaya. Shri Bhagavanuvacha Ananya Chintayanto Mam Ye Jana Paryupasate Tesha Nikta Viyuktanam Yogakshemam Vayam Yaham. Mahodaya, one small observation. Yogakshemau vahamyaham. Yogakshemam Vaham Yaham. Dhanyavadaha Mahodaya. Vinay Mahodaya. परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे Dhanyavadaha Mahodaya. Vasanti Bhagini. आर्ता विषण्णा शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्ति. Dhanyavadaha Bhagini. Sudha Bhagini. कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणामि इति श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रं सम्पूर्णम्. ॐ तत्सत्. Dhanyavadaha Bhagini. We will do one more round of practice of the Phalashruti shlokas. Participants who haven't got a chance till now, I request the participants to raise their hands. Atmaram Mahodaya. Shri Bhishma Uvacha. श्री फलस्तुति इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रदिव्यानाम् अशेषेण प्रकीर्तितम्. Dhanyavadaha Mahodaya. Ramanathan Mahodaya. Ram. Ram. Ya itam trunaya nityam yacchapi parikirtaye natvam prapnuyat kinjit somudrega samanavaga. Dhanyavadaha Mahodaya. Participants, please raise your hand. Tungabhadra Bhagini. Ya idam shrunuyan nityam. Yayidam shrunayan nityam yaschapi parikirtayet nashubham prapnuyat kinchit somutreha cha manavah. Dhanyavadaha Bhagini. Thank you. Shrutakirti Bhagini. Vedanta go brahmanasyat. वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमुद्रः स्यात् शूद्रः सुखमवाप्नुयात्. Dhanyavadaha Bhagini. Jyotsna Bhagini. Dharmarthi. धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी च Arthamapnuyat. कामना Kamanavapnuyat kami. प्रजार्थी चाप्नुयात् प्रजाम्. Dhanyavadaha Bhagini. Jambunathan Mahodaya. भक्तिमान् यस्य दोत्याय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नाम् एतत् प्रकीर्तयेत्. Dhanyavadaha. Ram. Thanks.
Participants who would like to chant the shlokas, please raise your hand. Who have not got a chance till now, please raise your hand. Subhashri Bhagini. Ram Ram. Shruyate. न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बालरूपगुणान्वितः। धन्यवादः भगिनी. धन्यवादः। आरती भगिनी. रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः। राम राम भगिनी. धन्यवादः भगिनी. Now we will once again chant the Phalashruti completely. From the first shloka of the Phalashruti, we will chant the Phalashruti again. Bhishma uvacha itidam kirtaniyasya keshavasya mahatmanah namnam sahasram divyanam asheshena prakirtitam ya idam shrinuyan nityam यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम् भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमधीयानः श्रद्धा भक्ति समन्वितः युज्येतात्मसुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौः स चन्द्रार्कनक्षत्रा
खन्दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मः धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमञ्चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीन्लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतः विष्णोर्व्यासेन कीर्तितम् पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नम इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्राता भव जनार्दन श्रीभगवानुवाच यो मान्नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय ॐ नम इति व्यास उवाच वासनाद्वासुदेवस्य वासितं भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु त ॐ नम इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैर्नित्यम् श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम नाम वरानन ॐ नम इति ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे
सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे ॐ नम इति संजय उवाच यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे आर्ता विषण्णाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि इति श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रं सम्पूर्णम् ॐ तत्सत् Ram Ram Ram. We will end today's session here. सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः राम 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 धन्यवादः भगिनी।